साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देवं सर्वकार्येषु सर्वदा। श्रीमहागणाधिपतये नमः। ऋणविमोचक अङ्गारकस्तोत्रम्। स्कन्द उवाच। ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्? ब्रह्मोवाचः। वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। श्रीमदङ्गारकस्तोत्रमहामन्त्रस्य गौतमी ऋषिः, अनुष्टुप्छन्दः, अङ्गारको देवता। मम ऋणो विमोचनार्थे जपे विनियोगः। ध्यानम्। रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदच्चधरासुतः मङ्गलो भूमिपुत्रश्चे ऋणहार्तधनप्रदः। स्थिरासनो महाकायः सर्वकामफलप्रदः। लोहितो लोहिताक्षतस्य सामगानं कृपाकरः। धरत्मञ्जः कुजो भौमे भूमिजो भूमिनन्दनः। अङ्गारको यमच्छैव सर्वरोगः पारकः। पृष्ठे कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः पठेत् प्रयतः ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयः। अङ्गारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते। मामशेषारुणमासु विनाशिनया रक्तगन्धैश्चे पुष्पैश्चे धूपदीपैर्गुडोदकैः मङ्गलं पूजयित्वा तु दीपं तत्त्वा तदन्तिके ऋणरेखाः प्रवक्तव्यया अङ्गारेण तदग्रतः तास्य प्रमार्जयेत् स्यात् वामपादेन संस्पृशन्। मूलमन्त्रम्। अङ्गारकमहीपुत्रा भगवान् भक्तवत्सला नमोऽस्तु ते मम शेषऋणमासु विमोचय। एवं कृतेन सन्देहो ऋणं हित्वा धनी भवेत्। महतीं श्रियामाप्नोति ह्यापरो धनो यथा। आर्चम्। अङ्गारकमहीपुत्रा भगवान् भक्तवत्सला नमोऽस्तु ममाशेषा ऋणमासु विमोचय। भूमिपुत्रा महातेजा सेतोद्भवपिनाकिनः ऋणार्तस्वां प्रसन्नोऽस्मि गृहाणार्थं नमोऽस्तु ते। इति श्री ऋणविमोचक अङ्गारकस्तोत्रं सम्पूर्णम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं गुरु मे देवं सर्वकार्येषु सर्वदा श्रीमहागणाधिपतये नमः। ऋणविमोचक अंगारक स्तोत्रम्। स्कन्द उवाच। ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्? ब्रह्मोवाचः। वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामधम्। श्रीमदङ्गारकस्तोत्रमहामन्त्रस्य गौतमी ऋषिः, अनुष्टुप् छन्दः, अङ्गारको देवता। मम ऋणो विमोचनार्थे जपे विनियोगः। ध्यानम्। रक्तमाल्यां भरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदच्चधरासुतः मङ्गलो भूमिपुत्रश्चे ऋणहार्तधनप्रदः स्थिरासनो महाकायः सर्वकामफलप्रदः लोहितो लोहताक्षतस्य सामगानं कृपाकरः धरत्मञ्जः कुजो भौमे भूमिजो भूमिनन्दनः अङ्गारको यमच्छैव सर्वरोगः पारकः। पृष्ठे कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः पठेत् प्रयतः ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयः। अङ्गारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते। मामशेषारुणमासु विनाशिनया रक्तगन्धैश्चे पुष्पैश्चे धूपदीपैर्गुडोदकैः मङ्गलं पूजयित्वा तु दीपं तत्त्वा तदन्तिके ऋणरेखाः प्रवक्तव्यया अङ्गारेण तदग्रतः तास्य प्रमार्जयेत् स्यात् वामपादेन संस्पृशन्। मूलमन्त्रम्। अङ्गारकमहीपुत्रा भगवान् भक्तवत्सला नमोऽस्तु ते मम शेषऋणमासु विमोचय। एवं कृतेन सन्देहो ऋणं हित्वा धनी भवेत्। महतीं श्रियामाप्नोति ह्यापरो धनो यथा। आर्षम्। अङ्गारकमहीपुत्रा भगवान् भक्तवत्सला नमोऽस्तु ममाशेषा ऋणमासु विमोचय। भूमिपुत्रा महातेजा सेतोद्भवपिनाकिनः ऋणार्तस्वां प्रसन्नोऽस्मि गृहाणार्थं नमोऽस्तु ते। इति श्री ऋणविमोचक अङ्गारकस्तोत्रं सम्पूर्णम्। गुरुर्देवो महेश्वरः। गुरुर्साक्षात् परब्रह्म। प्रभा निर्विघ्नं कुरु मे देवं सर्वकार्येषु सर्वदा। श्रीमहागणाधिपतये नमः। ऋणविमोचक अङ्गारकस्तोत्रम्। स्कन्द उवाच। ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्? ब्रह्मोवाचः। वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। श्रीमदङ्गारकस्तोत्रमहामन्त्रस्य गौतमी ऋषिः, अनुष्टुप् छन्दः, अङ्गारको देवता। मम ऋणो विमोचनार्थे जपे विनियोगः। ध्यानं रक्तमाल्यां भरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदच्चधरासुतः मङ्गलो भूमिपुत्रश्चे ऋणहार्तधनप्रदः स्थिरासनो महाकायः सर्वकामफलप्रदः लोहितो लोहिताक्षतस्य सामगानं कृपाकरः धरत्मञ्जः कुजो भौमे भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगः पारकः। पृष्ठे कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः पठेत् प्रयतः ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयः। अङ्गारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते। मामशेषारुणमासु विनाशिनया रक्तगन्धैश्चे पुष्पैश्चे दीपधूपापै धूप धूपदीपैर्गुडोदकैः मङ्गलं पूजयित्वा तु दीपं तत्त्वा तदन्तिके ऋणरेखाः प्रवक्तव्यया अङ्गारेण तदग्रतः तास्य प्रमार्जयेत् स्यात् वामपादेन संस्पृशन्। मूलमन्त्रम् अङ्गारकमहीपुत्रा भगवान् भक्तवत्सला नमोऽस्तु ते मम शेषऋणमासु विमोचय। एवं कृतेन सन्देहो ऋणं हित्वा धनी भवेत्। महतीं श्रियामाप्नोति ह्यापरो धनो यथा। आर्चम् अङ्गारकमहीपुत्रा भगवान् भक्तवत्सला नमोऽस्तु ममाशेषा ऋणमासु विमोचय। भूमिपुत्रा महातेजा सेतोद्भवपिनाकिनः ऋणार्तस्वां प्रसन्नोऽस्मि गृहाणार्थं नमोऽस्तु ते। इति श्री ऋणविमोचक अङ्गारकस्तोत्रं सम्पूर्णम्।